अभिवादये, अहमस्मि संजय दत्त सती, अत्र भवतां भवतीनाञ्च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः। ह्यः पश्चिम बंगाल प्रांते द्वितीय चरणस्य निर्वाचने जलपाईगुड़ी, दार्जिलिंग, उत्तर दक्षिण दिनाजपुर, मालदा, बीरभूमि जनपदानां 55 पदेभ्यः 80 प्रतिशतक मितं मतदानं अभूत्। राज्ये स्वतंत्र निष्पक्ष निर्वाचनाय सुरक्षायाः विशिष्ट प्रयासाः विहिताः आसन्। निर्वाचनायोगम् आलोचयन्तीं तृणमूल कांग्रेस दलाध्यक्षां ममता बनर्जीम् आलक्ष्य नैर्वाचनिक सभायां प्रधानमन्त्रिणा अभाषयत् यतो हि तृणमूल कांग्रेस दलेन स्वपराजयः स्वीकृतः अतस्तेन अपभाषणं विधीयते। सोब्रवीद् यत् यदि बनर्जी स्वशासनकाले शिक्षा, विपन्नता, निरुद्योग संबंधी समस्यानां अपायार्थम् उपायान् अकरिष्यत् तर्हि निर्वाचनायोगं प्रति दुरभियानस्य आवश्यकता न अभविष्यत्। पाकिस्तानस्थ आतंकी संघटन नेतु मसूद अजहरस्य प्रतिबंध संबंधी भारतीय प्रयासे विघ्नम् उत्पादयतः चीनदेशस्य यात्रायां उच्चस्तरीय प्रतिनिधिमण्डलेन सह गतः भारतीय रक्षामंत्री शंघाई नगरे वर्तते। असौ अद्य चीनदेशीय रक्षामंत्रिणा सह द्विपक्षीय वार्तालापं विधास्यति। दीर्घकालिक अवकाशात् परम् अद्य देहल्यां सम विषम योजनायै महत्वपूर्ण दिनमस्ति। अवधेयं यत् शासकीय आश्वासनात् अनन्तरं ऑटो टैक्सी संघेन स्वकार्य स्थगनं प्रत्यावर्तितम्। संप्रति द्रुतवार्ताः। केन्द्रीय नगर विकास मंत्री वेंकैया नायडू समभाणीत् यत् ये गृहनिर्मातारः समयेन गृहं निर्माय न प्रत्यर्पयिष्यन्ते तेभ्यः कठोर कार्याचरणं विधास्यते। सोब्रवीद् यत् एतत् सम्बन्धि विधेयकम् उभयोः सदनयोः अभ्युपगतमस्ति। केन्द्रीय गृहमंत्री राजनाथ सिंहो ब्रवीद् यत् आगामि दिनेषु भारतम् आर्थिक दृशा विश्वस्य महाशक्तिः भविष्यति। उत्तर प्रदेशे एकस्मिन् दलीयोपवेशने सोभाणीत् यत् अद्यत्वे न कोऽपि देशः भारतम् अगणित्वा प्रवर्तयितुं शक्नोति। प्रतिकूल वैश्विक आर्थिक परिस्थितिम् आलक्ष्य वित्त मंत्री अरुण जेटली विकसित देशान् प्रति समभाणीत् यत् ये स्वनीत्या अन्य देशेषु पतित प्रभावस्य अन्वीक्षणं कुर्युः। अन्ताराष्ट्रिय मुद्रा कोशं परामर्शयन् सोभाणीत् यत् असौ निज संसाधनानां स्थितिं दृढयितुं प्रयासान् विदध्यात्। प्रधानमंत्री ह्यः रामकृष्ण मिशन संस्थायाः प्रमुखं रुग्णं स्वामी आत्मास्थानन्दम् अमिलत्। भारत ईरान देशयोर्मध्ये पारस्परिक सम्बन्धानां दृढीकरणाय सहमति अभूत्। क्रमेस्मिन् ईरानस्य तैलवादि क्षेत्र सम्बन्धि संयुक्त उद्यमेषु भारतीय निवेश मेधितुं सहमति जाता। भारत ईरान देशयोः विदेश मन्त्रिणोः वार्तायाम् उभयोः पक्षयोः सहमति अभूत्, यत्र आभ्यां प्राथम्येन व्यापार सन्धिं, द्विस्तरीय कराधानापाय सन्धिं, द्विपक्षीय निवेश सन्धिं च आलक्ष्य वार्ताः सम्पादनाय भद्रतर प्रयासाः विधास्यन्ते, येन पारस्परिक निवेश व्यापारयोः कृते प्रोत्साहनं लभेत्। विगतैक सप्ताहात् देशस्य विभिन्न क्षेत्रेषु विशेष्य पश्चिमोत्कले घर्मातिशयात् जीवनं दुष्प्रभावितं दृश्यते। प्रान्तस्य तितिलागढ़ नगरं सर्वाधिकं घर्मस्थलं जातमस्ति, यत्र तापमानं प्रायः 44 अंश सेल्सियस मितम् आसीत्। राजधान्याम् अपि घर्मातिशयात् जीवनं दुष्प्रभावितं वर्तते। हन्देवाड़ायां कथित दुराचरण प्रकरणे सम्बन्ध युवती ह्यः सुपित्रा सह मुख्य न्यायिकाधिकारिणं समक्षम् उपस्थिता अभवत्। नैजं वक्तव्यं च अचकथत् यत् केनापि सैनिकेन तया सह दुर्व्यवहारः न कृतः। कोल्लम मंदिरे घटित दुर्घटना मनसि निधाय केरल उच्च न्यायालयस्य निर्देशानुसारेण ह्यः प्रसिद्ध त्रिशूरपुरम उत्सव आरब्ध। उत्सवेस्मिन् अष्ट मंदिरेषु देवतानां मूर्तिः वडक्कुनाथ मंदिरे नियन्ते। इक्वाडोर देशस्य पश्चिम समुद्र तटवर्ती स्थलेषु 7.8 प्रमित तीव्रवता शक्तिशाली भूकंपेन प्रायः 33 जनाः निहताः। उपराष्ट्रपतिना जॉर्ज ग्लेसेन निकटवर्ती 6 प्रांतेषु आपातस्थितिः उद्घोषिता। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।